चित्सभानायकम् वन्दे चिन्ताधिकफलप्रदम् अपर्णास्वर्णकुम्भाधकुचाश्लिष्टकळेबरम् विराट्हृदयपद्मस्थ त्रिकोणे शिवया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु श्रुतिस्तम्भान्तरे चक्रयुगे गिरिजया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु शिवकामी कुचाम्भोज सव्यभागपरिष्कृतः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु करस्थडमरुद्ध्वानपरिष्कृतरवागमः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु नारदब्रह्म गोविन्द वीणातालमृदङ्गकैः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु जैमिनिव्याघ्रपाच्छेषस्तुतिस्मेरमुखम्बुजः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु किल्वविप्रैस्त्रयीमार्गपूजिताङ्घ्रिसरोरुहः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु मन्त्रनूपुरपद्पद्मझणझणिरदिन्मुखः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु अष्टलक्ष्मीप्रदातारम् शिष्टपालनतत्परम् इष्टार्थदायिनम् वन्दे ह्यष्टमूर्तिस्वरूपिणम् ॐ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः यस्मात् सर्वम् समुत्पन्नम् चराचरमिदम् जगति इदम् नमो नटेशाय तस्मै कारुण्यमूर्तये ॐ